श्री सरस्वत्यै नमः। श्री सरस्वती सहस्रनामावली। ॐ वाचे नमः। ॐ वाण्यै नमः। ॐ वरदायै नमः। ॐ अन्ध्यायै नमः। ॐ वरारोहायै नमः। ॐ वरप्रदायै नमः। ॐ वृद्ध्यै नमः। ॐ वागीश्वर्यै नमः। ॐ वार्तायै नमः। ॐ वरायै नमः। ॐ वागीशवल्लभायै नमः। ॐ विश्वेश्वर्यै नमः। ॐ विश्ववन्द्यायै नमः। ॐ विश्वेशप्रियकारिण्यै नमः। ॐ वाग्वादिन्यै नमः। ॐ वाग्देव्यै नमः। ॐ वृत्तिदायै नमः। ॐ वृत्तिकारिण्यै नमः। ॐ वृद्धिन्यै नमः। ॐ वृद्धायै नमः। ॐ विषज्ञै नमः। ॐ वृष्ट्यै नमः। ॐ वृष्टिप्रदायिन्यै नमः। ॐ विश्वाराध्यायै नमः। ॐ विश्वमात्रे नमः। ॐ विश्वदात्र्यै नमः। ॐ विनायिकायै नमः। ॐ विश्वशक्त्यै नमः। ॐ विश्वसारायै नमः। ॐ विश्वायै नमः। ॐ विश्वविभावर्यै नमः। ॐ वेदान्तवेदिन्यै नमः। ॐ वेद्यायै नमः। ॐ विद्यायै नमः। ॐ वेदत्रयात्मिकायै नमः। ॐ वेदज्ञायै नमः। ॐ वेदजनन्यै नमः। ॐ विश्वायै नमः। ॐ विश्वविभावर्यै नमः। ॐ वरेण्यायै नमः। ॐ वाङ्मये नमः। ॐ वृद्धायै नमः। ॐ विशिष्टप्रियकारिण्यै नमः। ॐ विश्वदोवदनायै नमः। ॐ व्याप्तायै नमः। ॐ व्यापिन्यै नमः। ॐ व्यापकात्मिकायै नमः। ॐ व्याळज्ञै नमः। ॐ व्याळभूषाङ्के नमः। ॐ विरजायै नमः। ॐ वेदनायिकायै नमः। ॐ वेदान्तसंवेद्यायै नमः। ॐ वेदान्तज्ञानरूपिण्यै नमः। ॐ विभावर्यै नमः। ॐ विक्रान्तायै नमः। ॐ विश्वमित्रायै नमः। ॐ विधिप्रियायै नमः। ॐ अरिष्ठायै नमः। ॐ विप्रकृष्टायै नमः। ॐ विप्रवर्यप्रभूजितायै नमः। ॐ वेदरूपायै नमः। ॐ वेदमय्यै नमः। ॐ वेदमूर्त्यै नमः। ॐ वल्लभायै नमः। ॐ गौर्यै नमः। ॐ गुणवत्यै नमः। ॐ गोप्यायै नमः। ॐ गन्धर्वनगरप्रियायै नमः। ॐ गुणमात्रे नमः। ॐ गुणान्तस्तायै नमः। ॐ गुरुरूपायै नमः। ॐ गुरुप्रियायै नमः। ॐ गिरिविद्यायै नमः। ॐ कानदुष्टायै नमः। ॐ कायकप्रियकारिण्यै नमः। ॐ गायत्र्यै नमः। ॐ गिरिशाराध्यायै नमः। ॐ किरे नमः। ॐ गिरीशप्रियङ्कर्यै नमः। ॐ गिरिज्ञायै नमः। ॐ ज्ञानविद्यायै नमः। ॐ गिरिरूपायै नमः। ॐ गिरीश्वर्यै नमः। ॐ गीर्मात्रे नमः। ॐ गणसंस्तुत्यायै नमः। ॐ गणनीयगुणान्वितायै नमः। ॐ कूढरूपायै नमः। ॐ गुहायै नमः। ॐ गोप्यायै नमः। ॐ गोरूपायै नमः। ॐ कवे नमः। ॐ गुणात्मिकायै नमः। ॐ गुर्व्यै नमः। ॐ गुर्वम्बिकायै नमः। ॐ गुह्यायै नमः। ॐ केयजायै नमः। ॐ ग्रहनाशिन्यै नमः। ॐ गृहिण्यै नमः। ॐ ग्रहदोषज्ञै नमः। ॐ गर्वज्ञै नमः। ॐ गुरुवत्सलायै नमः। ॐ ग्रहात्मिकायै नमः। ॐ ग्रहाराध्यायै नमः। ॐ ग्रहपादाभिनाशिन्यै नमः। ॐ गङ्गायै नमः। ॐ गिरिसुधायै नमः। ॐ गम्यायै नमः। ॐ गजयानायै नमः। ॐ गुगस्तुदायै नमः। ॐ गरुडासनसंसेव्यायै नमः। ॐ गोमत्यै नमः। ॐ गुणशालिन्यै नमः। ॐ शारदायै नमः। ॐ शाश्वत्यै नमः। ॐ शैव्यै नमः। ॐ शाङ्कर्यै नमः। ॐ शङ्करात्मिकायै नमः। ॐ श्रियै नमः। ॐ शर्वाण्यै नमः। ॐ शतज्ञै नमः। ॐ शरच्चन्द्रनिवारणायै नमः। ॐ शर्मिष्ठायै नमः। ॐ शनमग्न्यै नमः। ॐ शतसाहस्ररूपिण्यै नमः। ॐ शिवायै नमः। ॐ शम्भुप्रियायै नमः। ॐ श्रद्धायै नमः। ॐ श्रुतिरूपायै नमः। ॐ श्रुतिप्रियायै नमः। ॐ शुचिस्मत्यै नमः। ॐ शर्मकर्यै नमः। ॐ शुद्धिदायै नमः। ॐ सिद्धिरूपिण्यै नमः। ॐ शिवायै नमः। ॐ शिवङ्कर्यै नमः। ॐ शुद्धायै नमः। ॐ शिवाराध्यायै नमः। ॐ शिवात्मिकायै नमः। ॐ श्रीमद्यै नमः। ॐ श्रीमय्यै नमः। ॐ श्राव्यायै नमः। ॐ श्रुत्यै नमः। ॐ श्रवणगोचरायै नमः। ॐ शान्त्यै नमः। ॐ शान्तिकर्यै नमः। ॐ शान्तायै नमः। ॐ शान्ताचारप्रियङ्कर्यै नमः। ॐ शीललभ्यायै नमः। ॐ शीलवत्यै नमः। ॐ श्रीमात्रे नमः। ॐ शुभकारिण्यै नमः। ॐ शुभवाण्यै नमः। ॐ शुद्धविद्यायै नमः। ॐ सिद्धचित्तप्रभूजितायै नमः। ॐ श्रीकर्यै नमः। ॐ श्रुतपापज्ञै नमः। ॐ सुभाष्यै नमः। ॐ सुशिवल्लभायै नमः। ॐ शिवेदरज्ञै नमः। ॐ शबर्यै नमः। ॐ स्वर्णीयगुणान्वितायै नमः। ॐ शौर्यै नमः। ॐ शिरीषपुष्पाभायै नमः। ॐ शमनिष्ठायै नमः। ॐ शमात्मिकायै नमः। ॐ शमान्वितायै नमः। ॐ समाराध्यायै नमः। ॐ श्रुतिकण्ठप्रभूजितायै नमः। ॐ शुद्ध्यै नमः। ॐ शुद्धिकर्यै नमः। ॐ श्रेष्ठायै नमः। ॐ श्रुதானந்தாयै नमः। ॐ शुभावहायै नमः। ॐ शाश्वत्यै नमः। ॐ सर्वज्ञायै नमः। ॐ सर्वसिद्धिप्रदायिन्यै नमः। ॐ सरस्वत्यै नमः। ॐ सावित्र्यै नमः। ॐ सन्ध्यायै नमः। ॐ सर्वेप्सितप्रदायै नमः। ॐ सर्वार्तिक्ने नमः। ओं सर्वमय्ये नमः। ओं सर्वविद्याप्रदायिन्ये नमः। ओं सर्वेश्वर्ये नमः। ओं सर्वपुण्याये नमः। ओं सर्गस्थित्यन्तकारिण्ये नमः। ओं सर्वाराध्याये नमः। ओं सर्वमात्रे नमः। ओं सर्वदेवनिषेविदाये नमः। ओं सर्वैश्वर्यप्रदाये नमः। ओं सत्याय नमः। ओं सत्ये नमः। ओं सत्त्वगुणाश्रयाय नमः। ओं स्वरक्रमपदागाराय नमः। ओं सर्वदोषनिषूदिन्ये नमः। ओं सहस्राक्षे नमः। ओं सहस्रास्याय नमः। ओं सहस्रपदसंयुधाय नमः। ओं सहस्रहस्ताय नमः। ओं सहस्रगुणालङ्कृतविग्रहाय नमः। ओं सहस्रशीर्षाय नमः। ओं सத்ரூபாய नमः। ओं स्वदाय नमः। ओं स्वाहाय नमः। ओं सुधामय्ये नमः। ओं षड्ग्रेन्दिवेदिन्ये नमः। ओं सेव्याय नमः। ओं सर्वलोकैकपूजिताय नमः। ओं स्तुत्याय नमः। ओं स्तुतिमयाय नमः। ओं सत्याय नमः। ओं सवितृप्रियकारिण्ये नमः। ओं संशयच्छेदिन्ये नमः। ओं साङ्ख्यवेद्याय नमः। ओं सङ्ख्याय नमः। ओं सदीश्वर्ये नमः। ओं सिद्धिदाय नमः। ओं सिद्धसम्पूजाय नमः। ओं सर्वसिद्धिप्रदायिन्ये नमः। ओं सर्वज्ञाय नमः। ओं सर्वशक्त्यै नमः। ओं सर्वसम्पत्प्रदायिन्ये नमः। ओं सर्वाशुभज्ञे नमः। ओं सुखदाये नमः। ओं सुखाये नमः। ओं संवित् स्वरूपिण्ये नमः। ओं सर्वसम्भीषण्ये नमः। ओं सर्वजगत्सम्मोहिन्ये नमः। ओं सर्वप्रियङ्कर्ये नमः। ओं सर्वशुभदाये नमः। ओं सर्वमङ्गलाय नमः। ओं सर्वमन्त्रमय्यै नमः। ओं सर्वतीर्थपुण्यफलप्रदायै नमः। ओं सर्वपुण्यमय्यै नमः। ओं सर्वव्याधिघ्ने नमः। ओं सर्वकामदायै नमः। ओं सर्वविघ्नहर्यै नमः। ओं सर्ववन्दितायै नमः। ओं सर्वमङ्गलायै नमः। ओं सर्वमन्त्रकर्यै नमः। ओं सर्वलक्ष्म्यै नमः। ओं सर्वगुणान्वितायै नमः। ओं सर्वान्तमय्यै नमः। ओं सर्वानन्दमय्यै नमः। ओं सर्वज्ञानदायै नमः। ओं सत्यनायिकायै नमः। ओं सर्वज्ञानमय्यै नमः। ओं सर्वराज्यदायै नमः। ओं सर्वमुक्तिदायै नमः। ओं सुप्रभायै नमः। ओं सर्वदायै नमः। ओं सर्वायै नमः। ओं सर्वलोकवशङ्कर्यै नमः। ओं सुभगायै नमः। ओं सुन्दर्यै नमः। ओं सिद्धायै नमः। ओं सिद्धाम्बायै नमः। ओं सिद्धमातृकायै नमः। ओं सिद्धमात्रे नमः। ओं सिद्धविद्यायै नमः। ओं सिद्धेशेदये नमः। ओं सिद्धरूपिण्ये नमः। ओं सुरूपिण्डये नमः। ओं सुगमय्यै नमः। ओं सेवकप्रियकारिण्ये नमः। ओं स्वामिन्ये नमः। ओं सर्वदायै नमः। ओं सेव्यायै नमः। ओं स्थूलसूक्ष्मा पराम्बिकायै नमः। ओं साररूपायै नमः। ओं सरोरूपायै नमः। ओं सत्यभूतायै नमः। ओं समाश्रयायै नमः। ओं स्थितस्थितायै नमः। ओं सरोजाक्षे नमः। ओं सरोजसनवल्लभायै नमः। ओं सरोर्हाभायै नमः। ओं सर्वाङ्के नमः। ओं सुरेन्द्रादिप्रपूजितायै नमः। ओं महादेव्यै नमः। ओं महेशान्यै नमः। ओं महासारस्वतप्रदायै नमः। ओं महासरस्वत्यै नमः। ओं मुक्तायै नमः। ओं मुक्तिदायै नमः। ओं मलनाशिन्यै नमः। ओं महेश्वर्यै नमः। ओं महानन्दायै नमः। ओं मह्यै नमः। ओं महालक्ष्म्यै नमः। ओं महाविद्यायै नमः। ओं मात्रे नमः। ओं मन्त्रवासिन्यै नमः। ओं मन्त्रगम्यायै नमः। ओं मन्त्रमात्रे नमः। ओं महामन्त्रफलप्रदायै नमः। ओं महामुक्त्यै नमः। ओं महानिध्यायै नमः। ओं महासिद्धिप्रदायिन्यै नमः। ओं महासिद्धायै नमः। ओं महामात्रे नमः। ओं महदाकारसम्भूतायै नमः। ओं महदाकारसंयुधायै नमः। ओं महायै नमः। ओं महेश्वर्यै नमः। ओं मूर्त्यै नमः। ओं मोक्षदायै नमः। ओं मणिभूषणायै नमः। ओं मेदकायै नमः। ओं मानिन्यै नमः। ओं मान्यायै नमः। ओं मृत्युघ्ने नमः। ओं मेरुरूपिण्यै नमः। ओं मदिराक्षे नमः। ओं मदावासायै नमः। ओं मगरूपायै नमः। ओं महेश्वर्यै नमः। ओं महामोहायै नमः। ओं महामायायै नमः। ओं मातॄणामूर्तिसंसिदायै नमः। ओं महापुण्यायै नमः। ओं मुदावासायै नमः। ओं महासम्पत्प्रदायिन्यै नमः। ओं मणिपूरैकनिलयायै नमः। ओं मधुरूपायै नमः। ओं महोत्कटायै नमः। ओं महासूक्ष्मायै नमः। ओं महाशान्तायै नमः। ओं महाशान्तिप्रदायिन्यै नमः। ओं मुनिस्तुतायै नमः। ओं मोहहन्त्र्यै नमः। ओं माधव्यै नमः। ओं माधवप्रियायै नमः। ओं मायै नमः। ओं महादेवसंस्तुत्यायै नमः। ओं महिषीगणपूजितायै नमः। ओं मृष्टानदायै नमः। ओं माहेन्द्र्यै नमः। ओं महेन्द्रपददायिन्यै नमः। ओं मत्यै नमः। ओं मदिप्रदायै नमः। ओं मेधायै नमः। ஓம் மத்தியலோக நிவாசின்யே நமக. ஓம் முக்கியாயே நமக. ஓம் மகாநிவாசாயே நமக. ஓம் மகாபாகியஜனாசிரிதாயே நமக. ஓம் மகிழாயே நமக. ஓம் மகிமாயே நமக. ஓம் மிருத்யுஹாரியே நமக. ஓம் மேதாபிரதாயின்யே நமக. ஓம் மேத்யாயே நமக. ஓம் மகாவேகவத்யே நமக. ஓம் மகாமோக்ஷபலப்பிரதாயே நமக. ஓம் மகாபிரபாவாயே நமக. ஓம் மகத்தே நமக. ஓம் மகாதேவ பிரியங்கரியே நமக. ஓம் மகாபோஷாயே நமக. ஓம் மகர்த்தே நமக. ஓம் முக்தாகார பூஷணாயே நமக. ஓம் மாணிக்ய பூஷணாயே நமக. ஓம் மந்த்ராயே நமக. ஓம் முக்கிய சந்திரார்த்த சேகராயே நமக. ஓம் மனோரூபாயே நமக. ஓம் மதஸ்ருத்தியை நமக. ஓம் மனஸ்ருத்தி பிரதாயின்யே நமக. ஓம் மகாகாருண்ய சம்பூர்ணாயே நமக. ஓம் மனோநமன வந்திதாயே நமக. ஓம் மகாபாதக ஜாலக்னே நமக. ஓம் முக்திதாயே நமக. ஓம் முக்தபூஷணாயே நமக. ஓம் மனோன்மயே நமக. ஓம் மகாஸ்தூலாயே நமக. ஓம் மகாகிருது ஃபலப்பிரதாயே நமக. ஓம் மகாபுண்ணிய ஃபலப்பிராயாயே நமக. ஓம் மாயா திரிபுர நாசின்யே நமக. ஓம் மகானசாயே நமக. ஓம் மகாமேதாயே நமக. ஓம் மகாமோதாயே நமக. ஓம் மகேஸ்வரியே நமக. ஓம் மாலாதரியே நமக. ஓம் மகோபாயாயே நமக. ஓம் மகாதீர்த்த ஃபலப்பிரதாயே நமக. ஓம் மகாமங்கள சம்பூர்ணாயே நமக. ஓம் மகாதாரித்ரிய நாசினியே நமக. ஓம் மகாமகாயே நமக. ஓம் மகாமேகாயே நமக. ஓம் மகாகாள்யே நமக. ஓம் மகாபிரியாயே நமக. ஓம் மகாபூஷாயே நமக. ஓம் மகாதேகாயே நமக. ஓம் மகாராஜ்ஞே நமக. ஓம் முதாலயாயே நமக. ஓம் பூரிதாயே நமக. ஓம் பாக்யதாயே நமக. ஓம் போக்யாயே நமக. ஓம் போக்யதாயே நமக. ஓம் போகதாயின்யே நமக. ஓம் பவான்யே நமக. ஓம் பூரிதாயே நமக. ஓம் பூத்யை நமக. ஓம் பூமியை நமக. ஓம் பூமி சுநாயிகாயை நமக. ஓம் பூததாத்ரே நமக. ஓம் பயஹரியை நமக. ஓம் பூக்த சாரஸ்வத பிரகாயை நமக. ஓம் புக்தியை நமக. ஓம் புக்தி பிரதாயை நமக. ஓம் போக்யை நமக. ஓம் பக்தியை நமக. ஓம் பக்தி பிரதாயின்யே நமக. ஓம் பக்த சாமுஜாயே பக்த சாயுஜிதாயே நமக. ஓம் பக்த ஸ்வர்கதாயே நமக. ஓம் பக்த ராஜிதாயே நமக. ஓம் பாக்யராத்யாயே நமக. ஓம் பவாராத்யாயே நமக. ஓம் பாக்ய சஞ்சன பூஜிதாயே நமக. ஓம் பவஸ்துத்யாயே நமக. ஓம் பானுமத்தியை நமக. ஓம் பவசாகர தாரிண்யே நமக. ஓம் பூத்யை நமக. ஓம் பூஷாயே நமக. ஓம் பூதேஷ்யே நமக. ஓம் பாலலோச்சன பூஜிதாயே நமக. ஓம் பூதாயே நமக. ஓம் பவ்யாயே நமக. ஓம் பவிஷ்யாயே நமக. ஓம் பவவித்யாயே நமக. ஓம் பவாத்மிகாயே நமக. ஓம் பாதாபஹாரிண்யே நமக. ஓம் பந்துரூபாயே நமக. ஓம் பவனபூஜிதாயே நமக. ஓம் பவக்னே நமக. ஓம் பக்திலப்யாயே நமக. ஓம் பக்தரக்ஷண தத்பராயே நமக. ஓம் பக்தார்த்தி சமன்யே நமக. ஓம் பாக்யாயே நமக. ஓம் போகநாத क्रोधत्यमायै नमः। ओं भुजङ्गभूषणायै नमः। ओं भीमायै नमः। ओं भीमाक्ष्यै नमः। ओं भीमरूपिण्यै नमः। ओं भाविन्यै नमः। ओं भ्रातृरूपायै नमः। ओं भारत्यै नमः। ओं भवनायिकायै नमः। ओं भाषायै नमः। ओं भाषावत्यै नमः। ओं भीष्मायै नमः। ओं भैरव्यै नमः। ओं भैरवप्रियायै नमः। ओं बुद्ध्यै नमः। ओं भासितसर्वाङ्गे नमः। ओं பூதிதாயை நமக. ஓம் பூதிநாயிகாயை நமக. ஓம் பாஸ்வத்தியை நமக. ஓம் பகமாலாயை நமக. ஓம் பிக்ஷாதன கிருதோத்தியமாயை நமக. ஓம் பிக்ஷுரூபாயை நமக. ஓம் பக்திகரியை நமக. ஓம் பக்தலக்ஷ்மி பிரதாயினி நமக. ஓம் பிரந்திக்னாயை நமக. ஓம் பிராந்தி ரூபாயை நமக. ஓம் பூதிதாயை நமக. ஓம் பூதிகாருண்யே நமக. ஓம் பிக்ஷணீயாயை நமக. ஓம் பிக்ஷுமாத்ரே நமக. ஓம் பாக்யவத் திருஷ்டி கோச்சராயை நமக. ஓம் போகவத்யை நமக. ஓம் போகரூபாயை நமக. ஓம் போக மோட்ச பலப்பிரதாயை நமக. ஓம் போகசாந்தாயை நமக. ஓம் பாக்யவத்யை நமக. ஓம் பக்தா கௌக விநாசின்யே நமக. ஓம் பிராமஸ்யை நமக. ஓம் பிரம்மஸ்வரூபாயை நமக. ஓம் பிருகத்யே நமக. ஓம் பிரம்மவல்லபாயை நமக. ஓம் பிரம்மதாயை நமக. ஓம் பிரம்மமாத்ரே நமக. ஓம் பிரம்மாண்யே நமக. ஓம் பிரம்மதாயின்யே நமக. ஓம் பிரம்மேஷே நமக. ஓம் பிரம்ம சம்ஸ்துத்யாயை நமக. ஓம் பிரம்மவேத்யாயை நமக. ஓம் புதப்பிரியாயை நமக. ஓம் பாலேந்து சேகராயை நமக. ஓம் பாலாயை நமக. ஓம் பலிபூஜாகர பிரியாயை நமக. ஓம் பலதாயை நமக. ஓம் பிந்து ரூபாயை நமக. ஓம் பாலசூரிய சமப்பிரபாயை நமக. ஓம் பிரம்மரூபாயை நமக. ஓம் பிரம்மமய்யை நமக. ஓம் பிரத்தன மண்டல மத்திகாயை நமக. ஓம் பிரம்மாண்யே நமக. ஓம் புத்திதாயை நமக. ஓம் புத்தையே நமக. ஓம் புத்தி ரூபாயை நமக. ஓம் புதேஸ்வரியை நமக. ஓம் பந்தக்ஷயகரியை நமக. ஓம் பாதாநாசின்யே நமக. ஓம் பந்துரூபிண்யே நமக. ஓம் பிந்த்வாலயாயை நமக. ஓம் பிந்துபூஷாயை நமக. ஓம் பிந்துநாத சமன்விதாயை நமக. ஓம் பீஜரூபாயை நமக. ஓம் பீஜமாத்ரே நமக. ஓம் பிரம்மாண்யே நமக. ஓம் பிரம்மகாரிண்யே நமக. ஓம் பகுரூபாயை நமக. ஓம் பலவத்யே நமக. ஓம் பிரம்மஜாயை நமக. ஓம் பிரம்மச்சாரிண்யே நமக. ஓம் பிரம்மஸ்துத்யாயை நமக. ஓம் பிரம்ம வித்யாயை நமக. ஓம் பிரம்மாண்டாதிப வல்லபாயை நமக. ஓம் பிரம்மேஷ विष्णुरूपायै नमः। ॐ ब्रह्मविषन्वीषसंस्थितायै नमः। ॐ बुद्धिरूपायै नमः। ॐ बुधेशान्यै नमः। ॐ बन्द्यै नमः। ॐ बन्धविमोचन्यै नमः। ॐ अक्षमालायै नमः। ॐ अक्षराकारायै नमः। ॐ अक्षरायै नमः। ॐ अक्षरबलप्रदायै नमः। ॐ अनन्दायै नमः। ॐ अनन्दसुगदायै नमः। ॐ अनन्दचन्द्रनिबाननायै नमः। ॐ अनन्दमहिमायै नमः। ॐ अघोरायै नमः। ॐ अनन्दगम्भीरसंहितायै नमः। ॐ अदृष्टायै नमः। ॐ अदृष्टदायै नमः। ॐ अनन्दायै नमः। ॐ अदृष्टभाग्यबलप्रदायै नमः। ॐ अरुन्धत्यै नमः। ॐ अव्ययीनादायै नमः। ॐ अनेकसद्गुणसंयुतायै नमः। ॐ अदृश्यायै नमः। ॐ अनेकलेखनिषेवितायै नमः। ॐ अनन्दायै नमः। ॐ आनन्दसुखदायै नमः। ॐ अघोरायै नमः। ॐ अघारस्वरूपिण्यै नमः। ॐ अशेषदेवतारूपायै नमः। ॐ अमृतरूपायै नमः। ॐ अमृतेश्वर्यै नमः। ॐ अनवत्यायै नमः। ॐ अनेकहस्तायै नमः। ॐ अनेकमाणिक्यभूषणायै नमः। ॐ अनेकविघ्नसंहर्त्र्यै नमः। ॐ अनेकाभरणान्वितायै नमः। ॐ अविद्यायै नमः। ॐ अज्ञानसंहर्त्र्यै नमः। ॐ अविद्याजालनाशिन्यै नमः। ॐ अभिरूपायै नमः। ॐ अनवत्याङ्क्यै नमः। ॐ अप्रतर्क्यगतिप्रदायै नमः। ॐ अகலங்கரூபிண்யே नमः। ॐ अनुग्रहपारायणायै नमः। ॐ अम्बरस्तायै नमः। ॐ अम्बरमयायै नमः। ॐ अम्बुजेक्षणायै नमः। ॐ अम्बिकायै नमः। ॐ अब्जकरायै नमः। ॐ अब्जस्तायै नमः। ॐ अंशुमध्यै नमः। ॐ अंशुशतदान्विदायै नमः। ॐ अम्बुजायै नमः। ॐ अनवरायै नमः। ॐ अगण्डायै नमः। ॐ अम्बुजासன மகாபிரியாयै नमः। ॐ அஜராமரசம்சேவ்யாयै नमः। ॐ அஜரசேவித வத்திகாयै नमः। ॐ மதுலார்த்தப்பிரதாयै नमः। ॐ அத்தியக்யாयै नमः। ॐ அத்யுதராयै नमः। ॐ அபயான்விதாयै नमः। ॐ அநாதவத்சலாयै नमः। ॐ அனந்தப்பிரியாयै नमः। ॐ அனந்தேப்சிதப்பிரதாयै नमः। ॐ அம்புஜாட்சே नमः। ॐ அம்புரூபாयै नमः। ॐ அம்புஜாதோத்பவ மகாபிரியாयै नमः। ॐ அகண்டாयै नमः। ॐ அமரஸ்துத்யாयै नमः। ॐ அமரநாயகபூஜிதாयै नमः। ॐ அஜேயாयै नमः। ॐ அஜசங்காஷாयै नमः। ॐ அஜ்ஞானநாசின்யே नमः। ॐ அபீஷ்டதாयै नमः। ॐ அக்தாयै नमः। ॐ அகநேனாयै नमः। ॐ அஸ்திரேஷ்यै नमः। ॐ அலக்ஷ்மிநாசின்யே नमः। ॐ அனந்தசாராयै नमः। ॐ அனந்தஸ்ரீயை नमः। ॐ அனந்தவிதிபூஜிதாयै नमः। ॐ அபீஷ்டாयै नमः। ॐ அமர்த்தியசம்பூஜாयै नमः। ॐ அஸ்தோதயவிர்ஜிதாयै नमः। ॐ अस्थिसच्छ्वान्तनिलयायै नमः। ॐ அஸ்திரரூபாयै नमः। ॐ அஸ்திரவத்यै नमः। ॐ அஸ்கலத்यै नमः। ॐ அஸ்கலத்ரூபாयै नमः। ॐ அஸ்கலத்வித்யாபிரதாயின்யே नमः। ॐ அஸ்கலத்சித்திதாयै नमः। ॐ அனந்தாयै नमः। ॐ அம்புஜாयै नमः। ॐ அமரநாயிகாयै नमः। ॐ அமேயாयै नमः। ॐ அசேஷபாபக்ஞே नमः। ॐ अक्षयसारस्वतप्रदायै नमः। ॐ जयायै नमः। ॐ जयन्त्यै नमः। ॐ जयदायै नमः। ॐ जन्मकर्मविवर्जितायै नमः। ॐ जगत्प्रियायै नमः। ॐ जगन्मात्रे नमः। ॐ जगदीश्वरवल्लभायै नमः। ॐ जात्यै नमः। ॐ जयायै नमः। ॐ जदामित्रायै नमः। ॐ जप्यायै नमः। ॐ जपनकारिण्यै नमः। ॐ जीवन्यै नमः। ॐ जीवनिलयायै नमः। ॐ जीवाख्यायै नमः। ॐ जीवधारिण्यै नमः। ॐ जाह्नव्यै नमः। ॐ जयायै नमः। ॐ जपवत्यै नमः। ॐ जातिरूपायै नमः। ॐ जयप्रदायै नमः। ॐ जनार्दनप्रियकर्यै नमः। ॐ दोषिणीयायै नमः। ॐ जगस्थितायै नमः। ॐ जगत्श्रेष्ठायै नमः। ॐ जगन्मायायै नमः। ॐ जीवनत्राणकारिण्यै नमः। ॐ जीवादुलधिकायै नमः। ॐ जीवजन्ये नमः। ॐ जन्मनिबर्हण्यै नमः। ॐ जाट्यविध्वंसनकर्यै नमः। ॐ जगत्योन्यै नमः। ॐ जयात्मिकायै नमः। ॐ जगदानन्दजनन्यै नमः। ॐ जम्प्ये नमः। ॐ जलजेक्ष्णायै नमः। ॐ जयन्त्यै नमः। ॐ जङ्गभूपज्ञे नमः। ॐ जनितज्ञानविग्रहायै नमः। ॐ जडायै नमः। ॐ जडावत्यै नमः। ॐ जप्यायै नमः। ॐ जपकर्तृप्रियङ्कर्यै नमः। ॐ जपकृत् पापसंहर्त्र्यै नमः। ॐ जपकृत् फलदायिन्यै नमः। ॐ जपापुष्प समप्रख्यायै नमः। ॐ जपाकुसुमधारिण्यै नमः। ॐ जनन्यै नमः। ॐ जन्मरहितायै नमः। ॐ ज्योतिर्वृत्त्यपिदायिन्यै नमः। ॐ जडाचूडचन्द्रात्यायै नमः। ॐ जगत्सृष्टिकर्यै नमः। ॐ जगत्राणकर्यै नमः। ॐ जाट्यवंसकर्त्रार्यै नमः। ॐ जयेश्वर्यै नमः। ॐ जगद्बीजायै नमः। ॐ जयावासायै नमः। ॐ जन्मभुवे नमः। ॐ जन्मनाशिन्यै नमः। ॐ जन्मान्त्यरहितायै नमः। ॐ जैत्र्यै नमः। ॐ जगद्योन्यै नमः। ॐ जपात्मिकायै नमः। ॐ जयलक्षणसम्पूर्णायै नमः। ॐ जयदानगृहोद्यमायै नमः। ॐ जम्बरात्यादि संस्तुत्यायै नमः। ओं जम्बारि बलदायिन्यै नमः। ओं जगत्रे हितायै नमः। ओं ज्येष्ठायै नमः। ओं जगत्रे वशङ्कर्यै नमः। ओं जगत्रेयम्बायै नमः। ओं जगत्यै नमः। ओं ज्वालायै नमः। ओं ज्वालितलोचनायै नमः। ओं ज्वालिन्यै नमः। ओं ज्वलनापासायै नमः। ओं ज्वलत्यै नमः। ओं ज्वलनात्मिकायै नमः। ओं जितारादिसुरस्तुत्यायै नमः। ओं जितक्रोधायै नमः। ओं जितेन्द्रियायै नमः। ओं जरामरणशून्यायै नमः। ओं जनित्र्यै नमः। ओं जन्मनाशिन्यै नमः। ओं जलजाभायै नमः। ओं जलमय्यै नमः। ओं जलशासनवल्लभायै नमः। ओं जलसस्तायै नमः। ओं जबारात्यायै नमः। ओं जनमङ्गलकारिण्यै नमः। ओं कामिन्यै नमः। ओं कामरूपायै नमः। ओं काम्यायै नमः। ओं कामप्रदायिन्यै नमः। ओं कामोल्यै नमः। ओं कामदायै नमः। ओं कर्त्र्यै नमः। ओं क्रतुकर्मबलप्रदायै नमः। ओं कृतज्ञज्ञै नमः। ओं क्रियारूपायै नमः। ओं कार्यकारणरूपिण्यै नमः। ओं कञ्जाक्षै नमः। ओं करुणारूपायै नमः। ओं केवलामरसेवितायै नमः। ओं कल्याणकारिण्यै नमः। ओं कान्तायै नमः। ओं गान्धिदायै नमः। ओं गान्धिरूपिण्यै नमः। ओं कमलायै नमः। ओं कमलावासायै नमः। ओं कमलोद्बलमालिन्यै नमः। ओं कुमुत्वत्यै नमः। ओं कल्याण्यै नमः। ओं कान्त्यै नमः। ओं कामेशवल्लभायै नमः। ओं कामेश्वर्यै नमः। ओं कमलिन्यै नमः। ओं कामदायै नमः। ओं कामवन्दिन्यै नमः। ओं कामधेन्वै नमः। ओं कञ्जनाक्ष्यै नमः। ओं कञ्जनाभायै नमः। ओं कलानिधियै नमः। ओं क्रियायै नमः। ओं कीर्तिकर्यै नमः। ओं कीर्त्यै नमः। ओं क्रतुश्रेष्ठायै नमः। ओं कृतेश्वर्यै नमः। ओं क्रतुसर्वक्रियास्तुतायै नमः। ओं क्रतुकृतप्रियकारिण्यै नमः। ओं क्लेशनाशकार्यै नमः। ओं कर्त्र्यै नमः। ओं कर्मदायै नमः। ओं कर्मबन्धित्यै नमः। ओं कर्मबन्धहर्यै नमः। ओं कृष्टायै नमः। ओं कल्मग्न्यै नमः। ओं कञ्जलोचनायै नमः। ओं कन्दर्पजनन्यै नमः। ओं कन्दायै नमः। ओं करुणायै नमः। ओं करुणावद्यै नमः। ओं क्लीङ्कारिण्यै नमः। ओं कृपाकारायै नमः। ओं कृपासिन्धवे नमः। ओं कृपावत्यै नमः। ओं करुणार्त्रायै नमः। ओं कीर्तिकर्यै नमः। ओं कल्मषज्ञै नमः। ओं क्रियाकर्यै नमः। ओं क्रियाशक्त्यै नमः। ओं कर्मरूपायै नमः। ओं कमलोद्भवकन्दिन्यै नमः। ओं कलायै नमः। ओं कलावत्यै नमः। ओं कूर्म्यै नमः। ओं कूटस्थायै नमः। ओं कञ्जसंस्थितायै नमः। ओं काளிकायै नमः। ओं कल्मषज्ञै नमः। ओं गमनीयजनान्वितायै नमः। ओं करपद्मायै नमः। ओं कराभीष्टप्रदायै नमः। ओं क्रतुफलप्रदायै नमः। ओं कौशिक्यै नमः। ओं कोशदायै नमः। ओं काव्यायै नमः। ओं कर्त्र्यै नमः। ओं कोशेश्वर्यै नमः। ओं कृशायै नमः। ओं कूर्मयानायै नमः। ओं कल्पलतायै नमः। ओं कालकूटविनाशिन्यै नमः। ओं कल्पोद्यानवत्यै नमः। ओं कल्पवनस्थायै नमः। ओं कल्पकारिण्यै नमः। ओं कदम्बकुसुमाभासायै नमः। ओं कदम्बकुसुमप्रियायै नमः। ओं कदम्बोद्यानमध्यस्थायै नमः। ओं कीर्तिदायै नमः। ओं कीर्तिभूषणायै नमः। ओं कुलमात्रे नमः। ओं कुलावासायै नमः। ओं कुलाचारप्रियङ्कर्यै नमः। ओं कुलनादायै नमः। ओं कामकलायै नमः। ओं कलानादायै नमः। ओं कलेश्वर्यै नमः। ओं कुन्दमन्दारपुष्पवायै नमः। ओं कबर्दस्थितचन्द्रिकायै नमः। ओं कवित्वदायै नमः। ओं गम्यमात्रे नमः। ओं कविमात्रे नमः। ओं कलाप्रदायै नमः। ओं तरुण्यै नमः। ओं तरुणीनादायै नमः। ओं तरादिव समाननायै नमः। ओं तृप्त्यै नमः। ओं तृप्तिप्रदायै नमः। ओं तर्क्यायै नमः। ओं तपन्यै नमः। ओं तापिन्यै नमः। ओं तर्पिण्यै नमः। ओं तीर्थरूपायै नमः। ओं त्रिदशायै नमः। ओं त्रिदशेश्वर्यै नमः। ओं त्रिदिवेश्यै नमः। ओं त्रिजनन्यै नमः। ओं त्रिमात्रे नमः। ओं त्र्यम्बकेश्वर्यै नमः। ओं त्रिपुरायै नमः। ओं त्रिपुरेशान्त्यै नमः। ओं त्र्यम्बकायै नमः। ओं त्रिपुराम्बिकायै नमः। ओं त्रिपुरश्यै नमः। ओं त्रयीरूपायै नमः। ओं त्रयीवेद्यायै नमः। ओं त्रयीश्वर्यै नमः। ओं त्रय्यन्तवेदिन्यै नमः। ओं ताम्रायै नमः। ओं तापत्रिदयहारिण्यै नमः। ओं तमालसदृशे नमः। ओं त्रात्रे नमः। ओं तरुणादित्यसन्निभायै नमः। ओं त्रैलोक्यव्यापिन्यै नमः। ओं तृप्तायै नमः। ओं तृप्तिकृते नमः। ओं तत्त्वरूपिण्यै नमः। ओं तुर्यायै नमः। ओं त्रैलोक्यसंस्तुत्यायै नमः। ओं त्रिगुणायै नमः। ओं त्रिगुणेश्वर्यै नमः। ओं त्रिपुरग्ने नमः। ओं त्रिमात्रे नमः। ओं त्र्यम्बकायै नमः। ओं त्रिगुणान्वितायै नमः। ओं दृष्णाश्चेतकर्यै नमः। ओं तृप्त्यायै नमः। ओं धिष्णायै नमः। ओं धिष्णस्वरूपिण्यै नमः। ओं दुलायै नमः। ओं दुलादिरहितायै नमः। ओं तत्तद्ब्रह्मस्वरूपिण्यै नमः। ஓம் திராணகர்த்ரே நமக. ஓம் திரிபாபக்தே நமக. ஓம் திரிபதாயே நமக. ஓம் திரிஷான்விதாயே நமக. ஓம் தத்யாயே நமக. ஓம் திரிசக்தியே நமக. ஓம் திரிபுதாயே நமக. ஓம் துர்யாயே நமக. ஓம் திரைலோகிய சுந்தரியே நமக. ஓம் தேஜஸ்கரியே நமக. ஓம் திரிமூர்த்தியாயே நமக. ஓம் தேஜோரூபாயே நமக. ஓம் திரிதாமதாயே நமக. ஓம் திருச்சக்கரகர்த்ரே நமக. ஓம் திரிபகாயே நமக. ஓம் துர்யாதீத பலப்பிரதாயே நமக. ஓம் தேஜஸ்வின்யே நமக. ஓம் தாபஹரியே நமக. ஓம் தாபோ பப்ளவநாசின்யே நமக. ஓம் தேஜோ கர்ப்பாயே நமக. ஓம் தபசாராயே நமக. ஓம் திரிபுராரி பிரியங்கரியே நமக. ஓம் தன்மியே நமக. ஓம் தாபச சந்துஷ்டாயே நமக. ஓம் தபனாங்கஜ பீஜனுதே நமக. ஓம் திரிலோச்சனாயே நமக. ஓம் திரிமார்காயே நமக. ஓம் திருதியாயே நமக. ஓம் திருதஸ்துதாயே நமக. ஓம் திரிசுந்தரியே நமக. ஓம் திரிபுதகாயே நமக. ஓம் துரிய பததாயின்யே நமக. ஓம் சுபாயே நமக. ஓம் சுபாவத்தியே நமக. ஓம் சாந்தாயே நமக. ஓம் சாந்திதாயே நமக. ஓம் சுபதாயின்யே நமக. ஓம் சீதலாயே நமக. ஓம் சூலின்யே நமக. ஓம் சீதாயே நமக. ஓம் ஸ்ரீமத்யை நமக. ஓம் சுபான்விதாயே நமக. ஓம் யோகசித்தி பிரதாயே நமக. ஓம் யோக்யாயே நமக. ஓம் யஜ்ஞேன பரிபூரிதாயே நமக. ஓம் யஜ்யாயே நமக. ஓம் யக்ஷியே நமக. ஓம் யஜ்ஞமய்யே நமக. ஓம் யக்ஷின்யே நமக. ஓம் யக்ஷி வல்லபாயே நமக. ஓம் யஜ்ஞப்பிரியாயே நமக. ஓம் யஜ்ஞபூஜ்யாயே நமக. ஓம் யஜ்ஞதுஷ்டாயே நமக. ஓம் யமஸ்துதாயே நமக. ஓம் யாமினீய பிரபாயே நமக. ஓம் யாம்யாயே நமக. ஓம் யஜனீயாயே நமக. ஓம் யசஸ்கரியே நமக. ஓம் யஜ்ஞகர்த்ரே நமக. ஓம் யஜ்ஞரூபாயே நமக. ஓம் யசோதாயே நமக. ஓம் யஜ்ஞசம்ஸ்துதாயே நமக. ஓம் யஜ்ஞேஷே நமக. ஓம் யஜ்ஞபலதாயே நமக. ஓம் யோகயோனியே நமக. ஓம் யஜுஸ்தாயே நமக. ஓம் யமீ சேவ்யாயே நமக. ஓம் யமாராத்யாயே நமக. ஓம் யமீ பூஜ்யாயே நமக. ஓம் யமீஸ்வரியே நமக. ஓம் யோகின்யே நமக. ஓம் யோகரூபாயே நமக. ஓம் யோககர்த்திருப்ரியங்கரியே நமக. ஓம் யோகயுக்தாயே நமக. ஓம் யோகமய்யே நமக. ஓம் யோக யோகீஸ்வராம்பிகாயே நமக. ஓம் யோகஞானாமயே நமக. ஓம் யோனியே நமக. ஓம் யமாத்தஷ்டாங்க யோகதாயே நமக. ஓம் யந்திரிதாகௌக சம்ஹராயே நமக. யமலோக நிவாரண்யே நமக. ஓம் யஷ்டி வெஷ்டீச சம்ஸ்துதாயே நமக. ஓம் யமாத்யஷ்டாங்க யோகயுஜே நமக. ஓம் யோகீஸ்வரியே நமக. ஓம் யோகமாத்ரே நமக. ஓம் யோகசித்தாயே நமக. ஓம் யோகதாயே நமக. ஓம் யோகாரூடாயே நமக. ஓம் யோகமய்யே நமக. ஓம் யோகரூபாயே நமக. ஓம் யவியஸ்யே நமக. ஓம் யந்திரரூபாயே நமக. ஓம் யந்திரஸ்தாயே நமக. ஓம் யந்திரபூஜ்யாயே நமக. ஓம் யந்திரிதாயே நமக. ஓம் யுககர்த்ரே நமக. ஓம் யுகமய்யே நமக. ஓம் யுகதர்ம விரஜிதாயே நமக. ஓம் யமுனாயே நமக. ஓம் யாமின்யே நமக. ஓம் யாம்யாயே நமக. ஓம் யமுனாஜல மத்தியகாயே நமக. ஓம் யாதாயாத பிரசன்னன்யே நமக. ஓம் யாதனானாம் நிகிருத்யந்தே நமக. ஓம் யோகவாசாயே நமக. ஓம் யோகிவந்தியாயே நமக. ஓம் யத்தச்சப்தஸ்வரூபிண்யே நமக. ஓம் யோகக்ஷேமமய்யே நமக. ஓம் யந்திராயே நமக. ஓம் யாவதக்ஷர மாதுர்காயே நமக. ஓம் யாவத் பதமய்யே நமக. ஓம் யாவத் சப்தரூபாயே நமக. ஓம் யதேஸ்வரியே நமக. ஓம் யத்ததீதாயே நமக. ஓம் யக்ஷமந்தியாயே நமக. ஓம் யத்வித்யாயே நமக. ஓம் யதி சம்ஸ்துதாயே நமக. ஓம் யாவத் வித்யாமயே நமக. ஓம் யாவத் வித்யாபிருந்த சுவந்திதாயே நமக. ஓம் யோகிகிருத் பத்மநிலையாயே நமக. ஓம் யோகிவரிய பிரியங்கரியே நமக. ஓம் யோகிவந்தியாயே நமக. ஓம் யோகமாத்ரே நமக. ஓம் யோகீஷ வரதாயினே நமக. ஓம் யக்ஷவந்தியாயே நமக. ஓம் யக்ஷபூஜ்யாயே நமக. ஓம் யக்ஷராஜ சுபூஜிதாயே நமக. ஓம் யஜ்ஞரூபாயே நமக. ஓம் யஜ்ஞதுஷ்டாயே நமக. ஓம் யாயஜுகஸ்வரூபிண்யே நமக. ஓம் யந்திராராத்யாயே நமக. ஓம் யந்திரமத்யாயே நமக. ஓம் யந்திரகர்த்திருப்ரியங்கரியே நமக. ஓம் யந்திராரூடாயே நமக. ஓம் யந்திரபூஜ்யாயே நமக. ஓம் யோகித்யானபராயணாயே நமக. ஓம் யஜனீயாயே நமக. ஓம் மமஸ்துத்யாயே நமக. ஓம் யோகயுக்தாயே நமக. ஓம் யசஸ்கரியே நமக. ஓம் யோகபத்தாயே நமக. ஓம் யதிஸ்துத்யாயே நமக. ஓம் யோகஜ்ஞாயே நமக. ஓம் யோகநாயக்கியே நமக. ஓம் ஏகஞானபிரதாயே நமக. ஓம் யக்ஷியே நமக. ஓம் யமபாதா விநாசினே நமக. ஓம் யோகி காமிய பிரதாத்ரியை நமக. ஓம் யோகி மோட்ச பிரதாயின்யே நமக. ஓம் ஸ்ரீ துர்கா லக்ஷ்மி சரஸ்வதி நமக. நானாவித பரிமள பத்திர புஷ்பாணி சமர்ப்பயாமி.